श्रीललिताम्बिकादशकं शार्दूलविक्रीडितच्छन्दः श्रीविद्यां परमेश्वरीं सुरनुतां श्रीचक्रमध्ये स्थितां बालार्कद्युतिभासुरां शशिनिभां चन्द्रार्धचूडान्वितां सवर्णाभरणोज्ज्वलां स्मितमुखीं रत्नाङ्गभूषान्वितां वन्दे श्रीललिताम्बिकां भगवतीं कामेश्वरालिङ्गितां कामेशीं कमलालयस्थितपरां कारुण्यपूर्णाननां कामारीप्रियमानसां कलिहरां कैवल्यसौख्यप्रदां कस्तूरीतिलकोज्ज्वलां कमलिनीं क्लीङ्कारबीजात्मिकां वन्दे श्रीललिताम्बिकां भगवतीं कामेश्वरालम्बिनीं ह्रीङ्कारीं त्रिपुराम्बिकां त्रिनयनां त्रैलोक्यरक्षाकरीं ऐङ्कारीं श्रितभक्तकल्पलतिकामार्तापहामाश्रयाम् अम्भोजस्थितसुन्दरीमनुपमामन्तर्मुखाराध्यतां वन्दे श्रीललिताम्बिकां भगवतीं कामेश्वरार्धाङ्गिनीं शम्भुध्यानपरां परार्थवपुषां शम्भोप्रियां शङ्करीं शान्तां सर्वकलात्मिकां सकलदां सौभाग्यसंवर्धिनीं सत्यज्ञानमयीमनन्तफलदां त्रैलोक्यसम्मोहिनीं वन्दे श्रीललिताम्बिकां भगवतीं कामेश्वराह्लादिनीम् अम्बामागमशास्त्ररत्नविनुता मर्धेन्दुचूडप्रियाम् आर्यां सन्मुनिसेवितामभयदां सर्वेश्वरीं सर्वगां वामाङ्गीं वरमालिनीं गुणवतीं वाणीरमासेवितां वन्दे श्रीललिताम्बिकां भगवतीं कामेश्वरप्रेयसीं कल्याणीं कमनीयसौम्यविभवां कन्दर्पकोट्युज्ज्वलां मल्लीचम्पकमालतीमुरुवकैर्मन्दारपुष्पार्चितां येन कूटविनाशिनीं भयहरां सद्धर्मसंवर्धिनीं वन्दे श्रीललिताम्बिकां भगवतीं कामेश्वरप्रेमिकां मीनाक्षीं करुणाकटाक्षविभवां ज्ञानप्रदां मोक्षदां मातङ्गीं मृदुभाषिणीं मणिलसत्ताटङ्कभूषोज्ज्वलां सर्वेशीं सनकादिवन्दितपदां सामप्रियां शाश्वतां वन्दे श्रीललिताम्बिकां भगवतीं कामेश्वरानन्दिनीं कामाक्षीं कलुषापहां सुखधरां मूकाम्बिकां निर्मलां विश्वेशीं विजयां विशालनयनां श्रीविश्वनाथप्रियां चण्डीं चण्डविनाशिनीं शरणदां सर्वार्थदां भैरवीं वन्दे श्रीललिताम्बिकां भगवतीं कामेश्वरोल्लासिनीम् श्यामां सुन्दररूपिणीं सुरुचिरां बालां प्रसन्नाननां गौरीं विन्ध्यनिवासिनीं विपुलदां गन्धर्वसंसेवितां देवीं श्रीपुरनायिकां परशिवां स्वर्णाभमेरुस्थितां वन्दे श्रीललिताम्बिकां भगवतीं श्रीकण्ठकामेश्वरीं वाराहीं वरदायिनीं सुमनसां वागीश्वरीं भारतीं वीणागानविलोलिनीं शुभकरीं विश्वाधिकां मङ्गलां श्रीमत्शङ्करदेशिकेन्द्रविनुतां श्रीचन्द्रमौळीप्रियां वन्दे श्रीललिताम्बिकां भगवतीं श्रीराजराजेश्वरीम्